वासुदेवाय नमः। गोप्यवचः अतः गोपिका स्तुतिः। गोप्यवचो जयति तेऽधिकं जन्मनां व्रजस्तयत इन्दिरा सत्सदत्रयी दैतदैष्यतां दीक्षतावकास्तैरितासवास्त्वां विचिन्तये शरदुशासये साधु जात सत सरसिजोदर श्रीमुषादिशा सुरतनाथ ते शुल्कदासिका भरत निघ्नतो नेह किं वदा विषयलाभयाद् व्यालराक्षसाद् वत्समारुतात् वैद्युतानलात् विषयात्मजात् विश्वतो भयात् दिशवते भयं रक्षितामो न खलु गोपिका नन्दनो भवान् अखिल देहिनाम् अन्तरात्मनिक विघ्नसाधितो विश्वगुप्तये सकल देवान् सत्त्वतां कुले विरचिता भयं विष्णुदूर्यते चरणमीयुषां संसितिर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिनां श्रीकरगृहा व्रजजनाद्यं वीरयोषितां निजलस्मया दोस्तु सुस्मिता भज सखे भवत् किङ्करिष्मनो जलरुहाननं चारुदर्शया प्रणतदेहिनां पापकर्षणं तृणचुरानुगं त्रिनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणकुचेषुना कृन्निरीक्षयं मधुरया गिरा पल्कुवाक्यया भुगमनोज्ञया पुष्करेक्षणा गिरिकैरिमां वीरमुह्यतीरदरसेतूनां प्याययस्वना तव कथामृतं तप्तजीवनं कविभिरीडितां कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिजातना प्रसितं प्रिया प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलं राशि संविदो प्रिया कुहकनो मनाक्षोभयन्ति चलसि यत् व्रजान् सारयन् पशून् नलिन सुन्दरामनाथ ते पदं शृणदृढाङ्कुरै सीदतीतिना कलिलकामना कान्त गच्छति दिनपरिचये नीलकुन्तलये वररुहाननं बिभ्रतावृतं घनरयशुलं दर्शयन् मुहुर्मनसि न स्मरां वीरयक्षसि प्रणतकामदं पद्मचार्चितं धरणिमण्डनं देयमापदे चरणपङ्कजं सन्तनं सते रमणस्तुते वल्बिलादिहं सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतरराविवश मारणं निरां वितरभीरते धरामृतम् अटति यद्भवान् नैकाननं तटीरार्यते त्वामपश्यतां कुटिलकुन्तलं श्रीमुखं च ते गलवोजेक्षतां तस्मृतिस्पृशं पतिसुतान्नया भातृबान्धवा न विलम्बते चट्टा गता गतिविरस्तवो गीतमोहिता तव प्रेषिता कस्य जन्निषे राशि संविदम्। क्षयोदयं प्रसुताननं प्रेमवीक्षणं बृहदुरस्य वीक्ष्यधामते मूरतिस्प्रिया मय्यते मना वनकचौकसां विकिरण्यते विकिरणमङ्गलं विश्वमङ्गलं यजमनाकच स्वस्त्रियात्मना स्वजनयधृजामयन्निसुजनं यत्ते सुजातु चरणां पूर्वं स्तनेषु भीतासनै प्रियदधे मयि करकसेषु ते नाटवीमसति तद्व्यतनेन कश्चित् कुर्माधिभिर्भ्रमतिभिर्भवदायुसाम्नायते सुजातु चरणां गुरुहं स्तनेषु धीतासनै प्रियदधे मयि कर्कशेषु ते नाटवीमसति तद् व्यतनेन कश्चित् कुर्माधिभिर्भ्रमतिभिर्भवदायुसाम्ना। हरि ओम तत्सत्। जय श्रीभगवते महाप्राण सविता दशमुखे पूर्वार्धे रासक्रीडायां गोपीगीतनामत्रिंशोत्सवः। श्रीकृष्ण गोविन्द हरि मुरारे हे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति भक्ति सुतौ तरुणौ गृहीत्वा प्रेमैकरूपा ससाभिलाषि। श्री कृष्ण गोविंद हरे मुरारे नाथेति नामा मुहुर्वदन्ति नाथेति नामा मुहुर्वदन्ति। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। भक्तवत्सल भगवान को जय।